Let's go. ओम हरि ओम श्री गुरुभ्यो नमः। ओम आपोष्टाय मयो भुवः प्राणहूर्जे ददातनां महेरणाय यक्षसे यो वः शिवतमूररः तस्याः वाजयते अनः उदते रवमातरः तस्मारङ्गमामौ यस्य क्षयाय जिन्वदा आपो जनयता जनः। हरिः ओम्। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरुः। ॐ आपो इष्टामयो भुवः स्तनूर्जे ददातनो रदः तस्याः भजयते अनः नरः तस्मारङ्गमामौ यस्य क्षयाय जिन्वदान् आपो जनयता जनः। शुद्धोदकस्नानं समर्पयामि अतः शुद्धोदकस्नानानन्तरेण ॐ युमं वस्त्राणि विवसा वसाते यहोरच्छिद्राहोपामन्त्राः बहवः वास्तोष्पदीन् विश्वारूपाण्यं विश्वं वस्त्रयुग्मं समर्पयामि। ॐ भूर्भुवस्वाहाय नमः। ॐ दिव्याः वस्त्रयुग्मं समर्पयामि। ॐ युमं वस्त्राणि विवसा वसाते नवोरच्छिद्रा ओपामन्त्राः बहवः वास्तोष्पदे विश्वारूपाण्यं विश्वं वस्त्रयुग्मं समर्पयामि। हरिः ॐ स्वस्तिः श्रीगुरुभ्यो नमः। अतः शुद्धोदकस्नानं समर्पयामि दिव्याः वस्त्रयुग्मं समर्पयामि। वस्त्रयुग्मानन्तरेण दिव्याः पुष्पं समर्पयामि। ॐ भूर्भुवस्वहाय नमः। ॐ धूमं वस्त्राणि नमो नमः। हरिः ॐ योपां पुष्पं वेदाः पुष्पवाहान् प्रजावाहान् पशुमान् भवति। ॐ या एवं वेदाः योपामायतनं वेद आयतनवान् भवति। चन्द्रमा आपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। ॐ या एवं वेद योपामायतनं वेद आयतनवान् भवति। चन्द्रमा आपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। ॐ भूर्भुवस्वः। ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। ॐ या एवं वेद योपामायतनं वेद आयतनवान् भवति। चन्द्रमा आपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। ॐ दिव्याः परिमलपत्रपुष्पाणि समर्पयामि। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो नारायणाय नमः। ॐ नमो भगवते वासुदेवाय नमः। ॐ श्रीशैलेशदयापात्रं दीभक्त्यादिगुणार्णवं यतीन्द्रं रवणं वन्दे रम्यजामातरं मुनिं। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। यो नित्यमच्युतपदाम्बुजयुग्मरुग्मा व्यामोहदस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दैकसिन्धोः श्रीरामानुजस्य चरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव निराविरामम् श्रीमत्तदङ्घ्रियुगलं प्रणतोऽस्मि नित्यं। भूतं सहान् भक्ताङ्ग्रेणुपरकालयतीन्द्रमेश्रान् तयपट्टनाथ
श्रीभक्तिसारकुलशेखर योगिवाहान् भक्ताङ्ग्रेणुपरकालयतीन्द्रमेश्वरान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्यादिकुलपतेर्वं कुलादिरामम् श्रीमत्तदङ्गयुगलं प्रणतोऽस्मि नित्यम् ॐ गुरवे सर्वलोकानां विजयदेववरोगिणां निधये सर्वविद्यानां श्रीगुरो दक्षिणामूर्तये नमः ॐ वनस्पतेरसोत्सन्नो गन्धाढ्यो गन्धवत्तमाम् आघ्रेय सर्वदेवानां रूपोऽयं प्रतिपश्यताम् ॐ दृश्यते यस्य नगरे शङ्खयात्रा दिने दिने तमहं शिरसा वन्दे राजानां कुलशेखरम् श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवन्तनाकोविदेति नादेति नागशयनेति जगन्निवासे श्यामापदं प्रतिपदं गुरु मे गोविन्दः जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु कृष्णा वृष्णे वंशप्रदीपः जयतु जयतु मेघश्यामलः कोमलाङ्गो जयतु जयतु वृत्ते वारणाचो मुकुन्दः मुकुन्दमूर्णां प्रणिपत्य याचे भवन्तमेकान्तनियन्तमर्थम् अविक्रते त्वच्चरणारविन्दे भवेमस्तु भवत्प्रसादात् अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः मध्यमध्यं पुनराचमनीयं समर्पयामि तदनन्तरेण महानिवेदनां च करिष्यमाणः हरिः ॐ हिरण्यपात्रं मठोः पूर्णं ददाति न लभ्योः सा नियति एकदा ब्रह्मण उपहरति एकदैव यजमानम् आयुस्तेजो ददाति ॐ तद्विष्णा परमं पदं तदा पश्यन्ति सूरयः दिवेव चक्षुराततं तद्विप्रास विपन्यबोधाग्रभागं तत्सविन्दते पर्याप्तानन्दरायाय सर्वस्तोमोदीरहस्ता उत्तमामर्भवति सर्वस्य चाप्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयति कृष्णार्णकं वीर्याणि प्रवोचं यः पार्थिवाणिं भास्कराय यत्परं सदस्तं त्रिचक्रमाणस्त्रेधोर्गायो कृष्णारराटमति विष्णापृष्ठमति विष्णुप्रेष्ठ कृष्णाध्युरसि विष्णोः ध्रुवमति वैष्णवमति विष्णवे स्वाहा कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः मङ्गलं कौसलेन्द्राय महानीयगुणाब्जने चक्रवर्ते समीराय सार्वभौमाय मङ्गलम् ॐ भूर्भुवस्वहाय नमः ध्रुवन्ते राजा वरुणः ध्रुवं देवो बृहस्पति ध्रुवन्ताद् इन्द्रश्च अग्निश्चां राष्ट्रान्धारयतां ध्रुवं ध्रुवं वेदोक्तदिव्यकर्पूरमङ्गलनीराजनं समर्पयामि शिरसा नमामि अतः मध्यमध्यं पुनराचमनीं समर्पयामि शिरसा नमामि धर्मो रक्षति रक्षिताय नमः शिरसा नमामि ॐ नमो नारायणाय नमः हरिः ॐ स्वस्तिः श्रीराम जय जय रामाय नमः हरिः ॐ स्वस्तिः अकालमृत्युमतनं सर्वव्याधिनिवारणं समस्वृतोपशमनं श्रीदेवी भूदेवी समेता श्रीरङ्गनाथस्वामिनेन सम्पूर्णकृपाशीर्वादसिद्धिरस्तु अस्तु तथास्तु